सुवर्चदार्चन्दपुत्रका अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम जनचाय नमः अस्यां शुभतिथौ यजमानस्य तेलंगाणा राष्ट्र अभिवृद्धि सिद्ध्यर्थं नूतन वैद्यशाला उस्मानिया वैद्यशाला निर्माण समये यथाशक्ति भूमि पूजा शंकुस्थापन कर्मणि कर्तुं मम अधिकार योग्यता सिद्धिरस्ति भवन्तो ब्रुवन्तु कर्तुं तव अधिकार योग्यता सिद्धिरस्तु गातुं यज्ञाय गातु ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वां कुचो किंद कुचो भूमिर्भूम न वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुव ओम ओषधय सम्मदन्ते सोमेन स राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि ओम ध्रुवन् इदन्नेनातिरोहति यज्ञमतन्वत वसन्तो अस्या सीदाज्ञो ओम नारायणाय नमः दामोदराय नमः संकर्षणाय नमः वरुणो ध्रुवं देवो बृहस्पतिः अन्नादमन्नाज्जायाददे आयंगौ पुष्णिरक्रमीद इट्ला मादनं पुरः पितरंच प्रयस्तुवः इट्ला पितॄणां स्तोत्रं चक्षुर्मनः देवी हिरण्य तस्मै देव अधिब्रवन् अयं च ब्रह्मणस्पतिः इंद्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि ओम इदान लेशेंस ना ओम शांति वेरी गुड स्याप्यै सर्वस्य दिच्यै सर्वमेव देना आप्नोति सर्वं जयति ओम नारायण ఏడుకొండలవాడ గోవింద బ్రాహ్మణేభ్యో వేదవిభ్యో దివే దివే నా శ్రీలంకేర్తయే దేత ఏవ దేవత ప్రీణాతి పర్యా